Hare Krishna, everyone. Srimad Bhagavatam, Canto 2, second part of recording हम कर रहे हैं। चैप्टर नंबर 4 से आखिरी तक important verses, total 13 verses will be there. You have to simply listen recording of Canto 2, Section 2. ॐ नमो भगवते वासुदेवाय। Chapter 4. Namo No, you have to Bhagavate simply listen. Nobody is Vasudevaya. repeating. This is recording only. Prabhuji, mute everybody. Prabhu ji unmute कीजिए। हरे कृष्णा। प्रभु जी आप म्यूट कीजिए प्लीज। हरे कृष्णा। I repeat, this is only recording in my voice of Canto 2 verses, chapter 4 onwards, important verses from Srimad Bhagavatam. ॐ नमो भगवते वासुदेवाय। Chapter 4, the process of creation, 2.4.2. आत्मजाया सुतागार पशुद्रविण बन्धुषु राज्ये चाविकले नित्यं विरूढां ममतां जहो। 2.4.15. यत् कीर्तनं यत् स्मरणं यदीक्षणं यद्वन्दनं यश्रवणं यत् अर्हणं लोकस्य सद्यो विधुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः। 2.4.18. किरातहूणान्ध्रपुलिन्दपुल्कषाः आभीरशुम्भायवनाखा कसादयः येन्ये च पापा यद् अपाश्रयाश्रयाः शुध्यन्ति तस्मै प्रभविष्णवे नमः। Chapter 8, questions by King Parikshit, 2.8.3. कथयस्व महाभाग यथाहम् अखिलात्मनि कृष्णे निवेश्य निस्सङ्गं मनस्त्यक्ष्ये कलेवरम्। 2.8.4. शृण्वतः श्रद्धया नित्यं गृणतश्च स्वचेष्टितं कालेन नातिदीर्घेण भगवान् विशते हृदि। 2.8.5. प्रविष्ट कर्णरन्ध्रेण स्वानां भवसरोरुहं धुनोति शमलं कृष्णः सलिलस्य यथा शरत्। 2.8.6. धौतात्मा पुरुष कृष्ण पादमूलं न मुञ्चति मुक्त सर्वपरिक्लेशः पान्तस्वशरणं यथा। Chapter 9, answers by citing the Lord's version, 2.9.31. Shri Bhagavanuvacha ज्ञानं परमगुह्यं मे। यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहाण गदितं मया। 2.9.33. अहं एवासं एवाग्रे नान्यद्यत् सदसत्परं पश्चाद् अहं यदेतच्च योऽवशिष्येत सोऽस्म्यहम्। 2.9.34. ऋतेऽर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो मायां यथा भासो यथा तमः। 2.9.35. यथा महान्ति भूतानि भूतेषु चावचेष्वणु प्रविष्टान् प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। 2.9.36. एतावत् एव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। Chapter 10, Bhagavatam is the answer to all questions. 2.10.6. निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम राम राम।